इदानीं वैयाकरणसिद्धान्तकौमुदी इति कश्चन ग्रन्थः। अस्य रचयिता भट्टोजिदीक्षितः इति। सः इमं ग्रन्थं रचितवान्, परन्तु तत्पूर्वमेव महर्षि पाणिनिः अष्टाध्यायी इति ग्रन्थं रचितवान्। अष्टाध्यायी नाम तत्र सूत्राणि एव वर्तन्ते, अर्थात् पाणिनिः सूत्रकारः इत्यपि कथ्यते। परन्तु सः सूत्रं रचितवान्, परन्तु तेन न पर्याप्तम्। अपि तु कदा कदा अपि इदानीं षष्चोटी इति सूत्रं वर्तते। षष्चोटी इति सूत्रेण तत्र तच्छ्लोकः इत्यत्र षष्चोटी इति सूत्रे तावत् किं वक्ति सः? षकारस्य छकारः विधीयते अनेन सूत्रेण इति वदति। अतिपरे षकारस्य छकारः इति। परन्तु तत् श्लोकः इत्यस्ति। तत् श्लोकः इत्यत्र तत्र तावत् अवर्णः नास्ति, अतिपरे नास्ति। अतः तत्र वार्तिककारः वक्ति छत्वम् अमीति वाच्यम् इति। अर्थात् केवलं सूत्रैः सर्वत्र रूपाणि न सिद्ध्यन्ति, अतः वार्तिककारः अपि आवश्यकः वर्तते। अतः वार्तिककारस्य आवश्यकता विद्यते इति कृत्वा तत्र कात्यायनः इति ऋषिः कश्चन आगत्य वार्तिकं रचितवान्। एवं न केवलं वार्तिकेन अलम्, अपि तु भाष्यमपि आवश्यकम् इति महर्षिः पतञ्जलिः आगत्य भाष्यं रचितवान्। तथा च एते सूत्रकारः महर्षि पाणिनिः, एवं वार्तिककारः कात्यायनः, भाष्यकारः पतञ्जलिः, एते मुनित्रय इति कथ्यन्ते अस्माकं शास्त्रे, अर्थात् व्याकरणशास्त्रे। तथा च प्रथमतः एते सूत्रं वार्तिकम् एवं भाष्यं च रचितवन्तः। तत्सर्वमपि मिलित्वा सौकर्याय, बालानां सौकर्याय अयं दीक्षितमहोदयः अर्थात् भट्टोजिदीक्षितमहोदयः वैयाकरणसिद्धान्तकौमुदी इति ग्रन्थं रचितवान्। तत्र ग्रन्थे आदौ कश्चन नियमः वर्तते। मङ्गलादीनि मङ्गलमध्यानि मङ्गलान्तानि च शास्त्राणि प्रथन्ते इति। यदि नियमः भवतां बुद्धौ उपस्थितिः भवति चेत्, भवताम् उपस्थितिः समीचीनं वर्तते चेत् मा लिखन्तु। यदि भवताम् उपस्थितिः न भवति चेत् लिखन्तु। अयं कश्चन नियमः वर्तते। मङ्गलादीनि मङ्गलमध्यानि मङ्गलान्तानि च शास्त्राणि प्रथन्ते इति कश्चन नियमः। मङ्गलादीनि मङ्गलमध्यानि मङ्गलान्तानि च शास्त्राणि प्रथन्ते इति भवतु। अस्य नियमस्य द्वितीयायाम् अस्य नियमस्य अयमर्थः, शास्त्रे अस्य नियमस्य इदानीं श्रूयते वा? श्रूयते? श्रूयते न श्रूयते?
अस्य नियमस्य अयम् अर्थः मंगलादीनि मध्यानि मंगलान्तानि च शास्त्राणि प्रथन्ते इत्यस्य ग्रन्थस्य आदौ मंगलाचरणं कर्तव्यम्। एवं ग्रन्थस्य मध्ये मंगलाचरणम् अन्ते अपि मंगलाचरणं यदि क्रियते तर्हि तादृशग्रन्थाः प्रसिद्धाः भवन्ति लोके। अतः प्रथमतः मंगलाचरणं करोति अयं दीक्षितमहोदयः। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते इति। अवगम्यते? तत्र श्लोकस्य अयम् अभिप्रायः। मुनित्रयं नमस्कृत्य इति। मुनित्रयं नाम एते सूत्रकारः महर्षि पाणिनिः, वार्तिककारः कात्यायनमहर्षिः, एवं भाष्यकारः पतञ्जलिमहर्षिः। तथा च मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च। तदुक्तिः तेषाम् उक्तिः परिभाव्य। तेषाम् उक्तिः नाम मुनित्रयाणाम् उक्तिः परिभाव्य। परिभाव्य नाम सम्यग् आलोच्य वैयाकरणसिद्धान्तकौमुदी इयं विरच्यते। वैयाकरणकौमुदी इति ग्रन्थः, कौमुदी नाम कौमुदी इव कौमुदी, तादृशग्रन्थः विरच्यते इति वक्ति। अत्र श्लोके वाक्यार्थः विद्यते कश्चन। तत्र प्रथमतः मुनित्रयं नमस्कृत्य इति प्रयोगं कृतवान् भट्टोजिमहोदयः। परन्तु भट्टोजिमहोदयः कश्चन महान् वैयाकरणः, परन्तु सः एव तत्र मुनित्रयं नमस्कृत्य इति अबद्धप्रयोगं कृतवान्। कुतः इति चेत् तत्र मुनित्रयं नमस्कृत्य इत्यत्र नमः पदं विद्यते। नमः इति पदस्य योगे चतुर्थी विभक्तिः तत्र भवितव्या। कुतः? अग्नये नमः, सर्वत्रापि एवमेव प्रयोगः खलु। अग्नये नमः इति। अग्निं नमः इति प्रयोगः नास्ति। अग्नये नमः, सूर्याय नमः, केशवाय नमः, माधवाय नमः, गोविन्दाय नमः इत्यादिषु सर्वत्रापि चतुर्थी विभक्ति प्रयोगः एव विद्यते। तथा च अत्रापि मुनित्रयं नमस्कृत्य इति प्रयोगं कृतवान्, परन्तु मुनित्रयाय नमस्कृत्य इति खलु वक्तव्यः। परन्तु कथं मुनित्रयं नमस्कृत्य इति प्रयोगः साधु भवति इति चेत्, भोः तत्र यथा नमः पदयोगे चतुर्थी विभक्तेः प्राप्तिः वर्तते, तथैव द्वितीया विभक्तेः अपि प्राप्तिः वर्तते। कथमिति चेत् नमस्कृत्य इत्यस्ति। नमस्काररूपः क्रियायाः कर्मीभूतः वर्तते मुनित्रयं। कर्मीभूतं मुनित्रयं। तथा च कर्मीभूतस्य कर्तुरीप्सिततमं कर्म इत्यनेन कर्मसंज्ञायां तत्र कर्मणि द्वितीया इति सूत्रेण द्वितीया विभक्तेः अपि प्राप्तिः वर्तते। तथा च नमस्काररूपक्रियायाः कर्मीभूतत्वात् तत्र द्वितीया विभक्तेः अपि प्राप्तिः वर्तते। एवं नमः पदयोगेन तत्र चतुर्थी विभक्तेः अपि प्राप्तिः वर्तते। तथा च का विभक्तिः अत्र आगच्छति इति प्रश्ने तत्र कश्चन नियमः वर्तते अस्माकं व्याकरणशास्त्रे। उपपदविभक्तेः कारकविभक्तिः बलीयसी इति। उपपदविभक्तिः नाम पदयोगेन, अर्थात पदम् आश्रित्य या विभक्तिः भवति सा विभक्तिः उपपदविभक्तिः इति कथ्यते।
तथा च नमः इति पदयोगेन नमस्वस्ति स्वाहा स्वधालं वषड्योगाच्च इति सूत्रेण तत्र पदनिमित्तेन अर्थात् पदम् आश्रित्य चतुर्थी विभक्तिः भवति, अतः सा विभक्तिः उपपदविभक्तिः इति कथ्यते। एवं द्वितीया विभक्तिः तावत् कारकविभक्तिः इति कथ्यते। कारकविभक्तिः नाम कर्म इति संज्ञां विधाय अनन्तरं विधीयमाना विभक्तिः कारकविभक्तिः। अर्थात् संज्ञा अनन्तरं विधीयमान कर्म करण कर्तु कर्ता इत्यादि संज्ञां विधाय अनन्तरं विभक्तिः आगच्छति चेत् सा विभक्तिः कारकविभक्तिः इति कथ्यते। तथा च अर्थात् क्रियायाः अर्थात् क्रियापेक्षं क्रियायाम् अन्वयः यः भवति सः क्रियाम् आश्रित्य या विभक्तिः भवति सा विभक्तिः कारकविभक्तिः। अत्र प्रकृते तावत् द्वितीया विभक्तिः कारकविभक्तिः वर्तते, चतुर्थी विभक्तिः उपपदविभक्तिः वर्तते। तथा च नियमः वर्तते उपपदविभक्तेः कारकविभक्तिः बलीयसी इति। उपपदविभक्तेः अर्थात् उपपदविभक्तिम् अपेक्ष्य कारकविभक्तिः बलीयसी अर्थात् सा बलिष्ठा वर्तते इति। तथा च बलिष्ठा इत्युक्तत्वात् अत्र का विभक्तिः भवति कारकविभक्तिः अर्थात् द्वितीया विभक्तिः एव भवति इति कृत्वा तथा च मुनित्रयं नमस्कृत्य इति यः प्रयोगः कृतवान् सः भट्टोजिमहोदयः साधुः एव वर्तते इति तस्य उत्तरम्। अवगतं वा? अवगतं? अनन्तरं प्रथमतः मुनित्रयं नमस्कृत्य इति वाक्यस्य वाक्यार्थः। अनन्तरं वक्ति तदुक्तिः परिभाव्य च इति। तदुक्तिः इत्यस्य विग्रहवाक्यम् एवं भवति तेषाम् उक्तयः तदुक्तयः ताः तदुक्तिः इति। विग्रहवाक्यं यदि उपस्थितिः भवति चेत् वदन्तु, नो चेत् कुत्रापि लिखन्तु। तेषाम् उक्तयः तदुक्तयः ताः तदुक्तिः इति। तेषाम् उक्तयः तदुक्तयः ताः तदुक्तिः इति। तेषाम् उक्तयः तदुक्तयः ताः तदुक्तिः इति। तथा च इदानीं तदुक्तिः परिभाव्य च अर्थात् परिभाव्य च इत्यस्य सम्यगालोच्य इत्यर्थः वर्तते। सम्यगालोच्य इति। तथा च इदानीम् अत्र परिभाव्य इत्यस्य सम्यगालोच्य इति अर्थम् उक्तवन्तः, परन्तु अस्माकं सर्वत्र परिभवशब्दस्य तिरस्कारार्थे प्रयोगः दृश्यते सर्वत्र। उदाहरणार्थम् अस्माकं कोशे एव वर्तते अनादरपरिभवः परिभावस्तिरस्क्रिया इति अमरकोशे एव वर्तते। अर्थात् परिभवशब्दस्य परि उपसर्गपूर्वक भूधातोः कः अर्थः विद्यते? तिरस्कारः इत्यर्थः विद्यते। तथा च तदुक्तिः परिभाव्य च इत्यस्य तदुक्तिः तिरस्कृत्य प्रथमं नमस्कृत्य इदानीं तिरस्कारं करोति चेत् कथं समीचीनं भवति? अतः परिभाव्य इति शब्दस्य कोऽर्थः इति जिज्ञासायां तत्र वक्ति भोः अत्र यद्यपि भवदुक्तरीत्या परिभवशब्दस्य अनादरः अर्थात् तिरस्कारः इत्यर्थः वर्तते, परन्तु न केवलं स एव अर्थः अपि तु अन्यः अपि अर्थात् अन्येपि अर्थाः विद्यन्ते। तत्र कथं ज्ञायते अन्ये अपि अर्थाः विद्यन्ते इति चेत् तत्र भोः सूत्रं करोति महर्षि पाणिनिः।
परौभुवः अवज्ञाने इति सूत्रम्. परौभुवः अवज्ञाने इति अर्थात परि उपसर्गपूर्वक भूधातोः अवज्ञाने अर्थात अनादरे घञ् प्रत्ययः भवति इति वक्ति. तत्र परि उपसर्गपूर्वक भूधातोः अनादरार्थे घञ् प्रत्ययः भवति परिभावः इति रूपं भवति इति वक्ति. परन्तु तत्र अनादरे घञ् प्रत्ययः घञ् क क ग घ घञ् घञ् प्रत्ययः भवति. तथा च घञ् प्रत्यये सति परिभावः इति रूपं सिद्ध्यति. परन्तु सूत्रकारः अवज्ञाने इति वक्ति. अवज्ञाने अर्थात अनादरे अर्थे एव परि उपसर्गपूर्वक भूधातोः घञ् प्रत्ययः भवति इति. परन्तु अवज्ञानार्थे अनादरार्थे भवति इति कुतः वक्तव्यं? कुतः इति चेत् तेन अनादरार्थे एव भवति इति नियमं कृतवान्. तथा च अनेन अस्माकं ज्ञायते अनादरार्थे एव नास्ति परिभवशब्दः अन्येष्वपि अर्थेषु विद्यते इति. नो चेत् अनादरार्थे एव परि उपसर्गपूर्वक भूधातोः घञ् प्रत्ययः भवति इति कुतः वक्तव्यं? घञ् प्रत्ययः भवति इत्येव अलं खलु. अनादरार्थे इति उक्तवान् सः महर्षि पाणिनिः. तेन अस्माकं ज्ञायते अन्येष्वपि अर्थेषु विद्यते इति. तथा च अन्येष्वपि अर्थेष्वपि विद्यते परिभवशब्दः. तथा च अन्येषु अर्थेषु नाम अत्र सम्यगालोच्य इत्यर्थेपि विद्यते इति स्वीकृत्य अत्र परिभाव्य इत्यस्य सम्यगालोच्य अर्थात् तेषाम् उक्तयः तदुक्तयः ताः सम्यगालोच्य अर्थात् महर्षि पाणिनि कात्यायन पतञ्जलि एतेषां वाक्यानां सम्यगालोच्य वाक्यानि सम्यगालोच्य अत्र वैयाकरणसिद्धान्तकौमुदी इयं ग्रन्थः इयं विरच्यते इति. वैयाकरणसिद्धान्तकौमुदी इत्यस्य विग्रहवाक्यम् एवं वर्तते. अन्ते सिद्धाः सिद्धान्ताः. अन्ते सिद्धाः सिद्धान्ताः. लिखन्तु अन्ते सिद्धाः सिद्धान्ताः अथवा सिद्धाः अन्ताः येषान्ते सिद्धान्ताः इत्यपि वक्तुं शक्यते. सिद्धः अन्तः येषान्ते इत्यपि वक्तुं शक्यते. अन्ते सिद्धाः सिद्धान्ताः इति भवतु. अन्ते सिद्धाः सिद्धान्ताः. वि आक्रियते अनेन इति व्याकरणं. वि आक्रियते अनेन इति व्याकरणं. वि आक्रियते अनेन इति व्याकरणं. व्याकरणम् अधीयते इति वैयाकरणाः. व्याकरणम् अधीयते इति व्याकरणम् अधीयते इति वैयाकरणाः. वैयाकरणानां सिद्धान्ताः वैयाकरणसिद्धान्ताः. सिद्धान्ताः वैयाकरणसिद्धान्ताः. वैयाकरणानां सिद्धान्ताः वैयाकरणसिद्धान्ताः. वैयाकरणसिद्धान्तानां कौमुदी इव कौमुदी वैयाकरणसिद्धान्तकौमुदी. वैयाकरणसिद्धान्तानां कौमुदी इव कौमुदी वैयाकरणसिद्धान्तकौमुदी. अर्थात वैयाकरणसिद्धान्तकौमुदी वैयाकरणानां यः सिद्धान्तः वर्तते
सः कौमुदी इव वर्तते इति। कौमुदी अर्थात् अत्र कौमुद्याः दृष्टान्तः दीयते। कौमुदी नाम चन्द्रस्य चन्द्रिका, चन्द्रस्य चन्द्रिका। तथा च इयं सिद्धान्तकौमुदी चन्द्रस्य चन्द्रिकावत् विद्यते इति। कुतः एतादृशदृष्टान्तः दीयते अनेन भट्टोजिमहोदयेन इति चेत्, भोः यदि अत्र एवमपि वक्तुं शक्यते सूर्यकिरणः सूर्यकिरणवत् इत्यपि वक्तुं शक्यते, परन्तु चन्द्रस्य किरणवत् इति वक्ति, चन्द्रस्य चन्द्रिकावत् इति। कुतः अयं दृष्टान्तः इति चेत्, बालाः इमं ग्रन्थं प्रविश्य सम्यक् अध्येतारः भवन्तु इति। यदि कौमुदी इति अनुक्त्वा यदि वयं सूर्यकिरणवत् इति वदामः तर्हि किं स्यात्, बालानां क्लेशः स्यात्। यद्यपि सूर्यकिरणः अपि किं करोति, तत्र अन्धकारं तिरस्कृत्य तत्र किरणेन ज्ञानं जायते अस्माकं। सूर्यकिरणाः अपि अस्माकं पदार्थानां ज्ञानं अस्माकम् आवहति, अर्थात् सूर्यकिरणेन ज्ञानं जायते। अन्धकारः दूरीकरोति सः, परन्तु दूरीकरोति, परन्तु क्लेशकरः भवति अस्माकं। प्रखरः विद्यते सूर्यकिरणः, अतः सूर्यकिरणस्य दृष्टान्तं न दीयते, अपि तु चन्द्रस्य चन्द्रिका इति। चन्द्रिका अपि किं करोति, अन्धकारं दूरीकरोति, एवमेव अस्माकं सन्तोषमपि जनयति। एवञ्च अयं ग्रन्थः सन्तोषं जनयति बालानाम् इति अवबोधनाय चन्द्रिकावत् अर्थात् कौमुदीवत् इति उक्तवान्। तथा च वैयाकरणसिद्धान्तकौमुदी इयं ग्रन्थः विरच्यते। इयं ग्रन्थः इति चेत् अत्र इयम् इति इदं शब्दः वर्तते। इदं शब्दस्य प्रयोगः तावत् इदमः सन्निकृष्टे इति सन्निकृष्टे इति वदति। अर्थात् इदमः प्रत्यक्षगतं, प्रत्यक्षे कश्चन पदार्थः भवति चेत् तदा एव इदं शब्दः प्रयोगः कर्तव्यः इति नियमः वर्तते। इदानीं भवतः पुरस्तात् पुरः पुस्तकं विद्यते, इदं पुस्तकम् इति वदति भवान्। अत्र पुरतः पुस्तकं नास्ति चेत्, इदानीं भवतां पुरतः घटः नास्ति, अयं घटः इति वदति भवान्? न वदति। अतः इदं शब्दस्य प्रयोगः कदा भवति चेत्, यदा प्रत्यक्षे कश्चन पदार्थः भवति तम् उद्दिश्य एव इदं शब्दप्रयोगः इति अस्ति नियमः शास्त्रे। तथा च इयं कौमुदी विरच्यते इति वदति, परन्तु इयं कौमुदी विरच्यते चेत् प्रत्यक्षे एव कौमुदी ग्रन्थः वर्तते चेत् पुनः कुतः सः रचनं करोति इति प्रश्नः जायते खलु। अतः अत्र इयम् इत्यस्य अयमर्थः न प्रत्यक्षगतम् इत्यर्थः। बुद्धौ मद्बुद्धिस्ता इयं कौमुदी इति, मद्बुद्धिस्ता इति अर्थात् भट्टोजिदीक्षितमहोदयस्य बुद्धौ वर्तते, बुद्धिस्था वर्तते इयं कौमुदी, अतः सा विरच्यते इत्यर्थः। तथा च इदानीं क्लेशः नास्ति। एवं विरच्यते इति अत्र लट्लकारप्रयोगं कृतवान्। विरच्यते इति प्रयोगः कथं साधु भवति? यतः कुतः इति चेत् उत्तरकाले सः रचनं करोति, तथा च तत्र लृट्लकारस्य प्रयोगः कर्तव्यः, अर्थात् विरचिष्यते इति वक्तव्यं, परन्तु विरच्यते इति लट्लकारः वर्तमानकालप्रयोगः कथं कृतवान् इति चेत्, अत्र भोः कश्चन नियमः वर्तते। वर्तमानसामीप्याद् वर्तमानव्यपदेशः इत्यस्ति कश्चन नियमः, वार्तिकः। वर्तमानसामीप्याद् वर्तमानव्यपदेशः इति वार्तिकः। तत्र वर्तमानसामीप्यात् अर्थात् उत्तरकाले एव ग्रन्थं रचयति चेत् तत्र वर्तमानकालस्य सामीप्यं वर्तते इति कृत्वा
तत्रापि लट्लकारप्रयोगः भवति इति कात्यायनमहर्षिः वदति। अतः अत्र विरच्यते इति लट्लकारस्य प्रयोगः साधु एव वर्तते, न तु असाधु इति तत्र ज्ञातव्यं भवति इति। एवञ्च अस्य श्लोकस्य एवम् अभिप्रायः। मुनित्रयं नमस्कृत्य, मुनित्रयम् अर्थात् महर्षिपाणिनिम् एवं वररुचिम् एवं कात्यायनम् एवं पतञ्जलिं च नमस्कृत्य तदुक्तिः तेषाम् उक्तिः परिभाव्य सम्यगालोच्य वैयाकरणसिद्धान्तकौमुदी इयं ग्रन्थः विरच्यते इत्यर्थः इति। अवगतं वा? यदि प्रश्नः विद्यते चेत् पुनरेकवारं पृच्छन्तु। श्वः चिन्तनं वक्तव्यं। भवतु। अद्य अलम्। हरये नमः।